प्रियमित्राणि नमो नमः। इदानीम् अग्रे तृतीयाविभक्तेः अभ्यासं कुर्मः। यदा वयं किमपि क्रीणीमः तदा यत् धनं दीयते तस्य तृतीयाविभक्तिः भवति। उदाहरणम्, अहं 10 रूप्यकैः एतां लेखनीं क्रीतवान्। अभ्यासः, अत्र कतिभिः रूप्यकैः किं क्रीतम् इति सूचितम् अस्ति। तदाधारेण वाक्यानि रचयत। यथा 8 पुस्तकम्, अहम् 8 रूप्यकैः एतत् पुस्तकं क्रीतवान्। 100 स्यूतः, अहं 100 रूप्यकैः स्यूतं क्रीतवान्। 12 किलोमीटर् शर्करा, अहं 12 रूप्यकैः किलोमितां शर्करां क्रीतवान्। 350 शाटिका, अहं 350 रूप्यकैः शाटिकां क्रीतवान्। 750 उत्पीठिका, अहं 750 रूप्यकैः उत्पीठिकां क्रीतवान्। 30 कर्तरी, अहं 30 रूप्यकैः कर्तरीं क्रीतवान्। अन्यत्रापि तृतीयाविभक्तिः भवति। तत् कुत्र इति इदानीं पश्यामः। निषेधार्थकः अलं शब्दः यत्र प्रयुज्यते तत्र तृतीयाविभक्तिः भवति। वस्तुतः अलम् इति एकम् अव्ययम् अस्ति। तस्य अर्थद्वयम्। एकः अर्थः मास्तु मास्तु इति निषेधः। अन्यः अर्थः भवति पर्याप्तं पर्याप्तम् इति पर्याप्तिः अर्थः अस्ति। तत्र पर्याप्तार्थकस्य अलं शब्दस्य योगे तु चतुर्थी विभक्तिः भवति। निषेधार्थकः अलं शब्दः यदा अस्ति तदा तु तृतीया विभक्तिः भवति। उदाहरणं, बालाः तूष्णीं तिष्ठन्तु अलं कोलाहलेन। अत्र कोलाहलः मास्तु इति कोलाहलस्य निषेधः क्रियते। अतः तृतीया विभक्तिः अस्ति अलं कोलाहलेन इति। अभ्यासः, आवरणान्तर्गतेन शब्देन अलं शब्दं योजयित्वा वाक्यानि रचयत। यथा जल्पनम्, अयि भगिन्यः अलं जल्पनेन। अग्रे, अतिविस्तरः, भोः मित्र अलम् अतिविस्तरेण। शोकः, भोः मातः अलं शोकेन। साहसम्, अलं साहसेन। अविवेकिता, अलम् अविवेकितया। धावनम्, अलं धावनेन। एतेषु वाक्येषु भोः मित्र, अयि भगिनी इत्यादिकं यदुक्तमस्ति तत् अन्यत् किमपि वक्तुं शक्यं, किन्तु शब्दः तृतीया विभक्तिश्च एवमेव उच्चारणीया। इदानीं मिश्रान् कांश्चित् अभ्यासान् कुर्मः। तत्र एकः अभ्यासः एवमस्ति, आवरणे दत्तानां शब्दानाम् उचितैः रूपैः रिक्तानि स्थलानि पूरयत इति। पाचकः छुरिका शाकं कर्तयति। पाचकः छुरिकया शाकं कर्तयति।
अर्जुनः बाणाः कौरवान् मारितवान्। अर्जुनः बाणैः कौरवान् मारितवान्। महिला सम्मार्जनी मार्जितवती। महिला सम्मार्जन्या मार्जितवती। चित्रकारः अङ्कन्यः कूर्चाः च चित्रं लिखति। चित्रकारः अङ्कनीभिः कूर्चैः च चित्रं लिखति। भवती का सह आगतवती। भवती कया सह आगतवती। ह्यः भवान् जननी सह कुत्र गतवान्। ह्यः भवान् जनन्या सह कुत्र गतवान्। दुष्टः सर्वे सह कलहं करोति। दुष्टः सर्वैः सह कलहं करोति। भवन्तः अपि वयं सह संस्कृतं पठन्तु। भवन्तः अपि अस्माभिः सह संस्कृतं पठन्तु। धनं विना जीवनं कठिनम्। धनेन विना जीवनं कठिनम्। दन्ताः विना चर्वणं न शक्यम्। दन्तैः विना चर्वणं न शक्यम्। भक्तिः विना पूजया कः लाभः। भक्त्या विना पूजया कः लाभः। भिक्षुकः आशा द्वारसमीपं गतवान्। भिक्षुकः आशया द्वारसमीपं गतवान्। विशेषता वक्तव्यं किमपि नास्ति। विशेषतया वक्तव्यं किमपि नास्ति। कलहः न्यायनिर्णयः न भवति। कलहेन न्यायनिर्णयः न भवति। सः ताडनं शुनकस्य कोपं वर्धयति। सः ताडनेन शुनकस्य कोपं वर्धयति। अश्रुविमोचनं कष्टस्य निवारणं न भवति। अश्रुविमोचनेन कष्टस्य निवारणं न भवति। औषधस्य उच्चारणमात्रं रोगः न अपगच्छति। औषधस्य उच्चारणमात्रेण रोगः न अपगच्छति। वेगदूतयानं सामिसुखयानं वा वयं धर्मस्थलं गच्छामः। वेगदूतयानेन सामिसुखयानेन वा वयं धर्मस्थलं गच्छामः। 10 दिनानि सः अस्वस्थः अस्ति। 10 दिनैः सः अस्वस्थः अस्ति। मित्र अलं चिन्ता उत्तिष्ठतु। मित्र अलं चिन्तया उत्तिष्ठतु। अग्रिमः अभ्यासः। अधः कोष्टके क विभागे एकवचनरूपं दत्तम् अस्ति। च विभागे 3 विकल्पाः सूचिताः सन्ति। च विभागे स्थितं शुद्धं बहुवचनरूपं रेखया अङ्कयत। उदाहरणं जनेन, जनेभ्यः, जनैः, जनाभिः। एतेषु जनैः इति शुद्धं रूपम्। अग्रे चोरेण, चोरैः, चोरेभ्यः, चोराणाम्। चोरैः इति शुद्धं रूपम्। दन्तेन, दन्ताभिः, दन्तेभिः, दन्तैः। दन्तैः इति शुद्धं रूपम्। भवता, भवतैः, भवद्भिः, भवताभिः। भवद्भिः
इति शुद्धं रूपम् भवत्या भवतीभिः भवताभिः भवतैः भवतीभिः इति शुद्धं रूपम् भगिन्या भगिनीभ्यः भगिनीभिः भगिन्याभिः भगिनीभिः इति शुद्धं रूपम् मया मयैः मयाभिः अस्माभिः अस्माभिः इति शुद्धं रूपम् तेन तैः तद्भिः ताभिः तैः इति शुद्धं रूपम् सर्वेण सर्वैः सर्वेणैः सर्वेभिः सर्वैः इति शुद्धं रूपम् कया कयाभिः कैः काभिः काभिः इति शुद्धं रूपम् लेखन्या लेखनीभिः लेखन्यैः लेखन्याभिः लेखनीभिः इति शुद्धं रूपम् आदौ एकं कोष्टकम् अस्ति कोष्ठके केचन सर्वनामशब्दाः कानिचन वाक्यानि च दत्तानि सन्ति अनन्तरं सूचना अस्ति रामः केन कैः सह किं कृतवान् इति उपरितनकोष्ठकं स्थूलतया निर्दिशति तदाधारेण सर्वनामशब्दानां तृतीयाविभक्तिं योजयन्तः उदाहरणानुसारं वाक्यानि रचयत इत्यस्ति तत्र प्रथमम् अस्ति सः चर्चां कृतवान् ते वादं कृतवान् वाक्यं वक्तव्यं भवति रामः तेन सह चर्चां कृतवान् तैः सह वादं कृतवान् इति ततः अग्रे एषः कथां पठितवान् एते पाठान् पठितवान् रामः एतेन सह कथां पठितवान् एतैः सह पाठान् पठितवान् सा गीतं गीतवान् ताः कार्यं कृतवान् रामः तया सह गीतं गीतवान् ताभिः सह कार्यं कृतवान् एषा आपणं गतवान् एताः विपणिं गतवान् रामः एतया सह आपणं गतवान् एताभिः सह विपणिं गतवान् भवान् गृहम् आगतवान् वा भवन्तः क्रीडितुम् आगतवान् वा रामः भवता सह गृहम् आगतवान् वा भवद्भिः सह क्रीडितुम् आगतवान् वा भवती कुत्र गतवान् आसीत् भवत्यः किमर्थं कलहं कृतवान् रामः भवत्या सह कुत्र गतवान् आसीत् भवतीभिः सह किमर्थं कलहं कृतवान् अहं धावितवान् वयं न उपविष्टवान् रामः मया सह धावितवान् अस्माभिः सह न उपविष्टवान् एवं सर्वनाम्नां तृतीयाविभक्तिरूपाणां विषये वयम् अभ्यासं कृतवन्तः इदानीं तृतीयाविभक्तिरूपाणि कथं भवन्ति इति जानीमः अकारान्तः पुल्लिङ्गः शब्दः चेत् बालेन बालैः
इत्येवम्। अकारान्तः नपुंसकलिङ्गशब्दः चेत् पुस्तकेन पुस्तकैः इत्येवं रूपाणि भवन्ति। आकारान्तस्त्रीलिङ्गशब्दः चेत् बालिकया बालिकाभिः इत्येवम्। ईकारान्तस्त्रीलिङ्गशब्दः चेत् लेखन्या लेखनीभिः इत्येवं रूपाणि भवन्ति। इकारान्तपुल्लिङ्गशब्दः चेत् हरिणा हरिभिः इत्येवम्। इकारान्तस्त्रीलिङ्गशब्दः चेत् मत्या मतिभिः इत्येवम्। इकारान्तनपुंसकलिङ्गशब्दः चेत् दध्ना दधिभिः इत्येवं रूपाणि भवन्ति। उकारान्तपुल्लिङ्गशब्दः चेत् गुरुणा गुरुभिः इत्येवम्। उकारान्तस्त्रीलिङ्गशब्दः चेत् धेन्वा धेनुभिः इत्येवम्। उकारान्तनपुंसकलिङ्गशब्दः चेत् मधुना मधुभिः इत्येवं रूपाणि भवन्ति। ऋकारान्तपुल्लिङ्गशब्दः चेत् पित्रा पितृभिः इत्येवम्। ऋकारान्तस्त्रीलिङ्गशब्दः चेत् मात्रा मातृभिः इत्येवं रूपाणि भवन्ति। ऋकारान्तपुल्लिङ्गशब्दः कर्तृशब्दः तत्सदृशाः शब्दाः सन्ति चेत् कर्त्रा कर्तृभिः, दात्रा दातृभिः इत्येवं रूपाणि भवन्ति। तृतीयाविभक्तिरूपाणि कीदृशानि भवन्ति इति वयं ज्ञातवन्तः। इदानीम् एतद्विषये अग्रिमम् अभ्यासं वयं कुर्मः। अधोनिर्दिष्टानां तृतीयाविभक्तिरूपाणि लिखत। उदाहरणं कविः इति पुल्लिङ्गशब्दः कविना कविभिः इति तृतीयाविभक्तिरूपं भवति। अग्रे च हिन्दुः हिन्दुना हिन्दुभिः। सेतुः सेतुना सेतुभिः। सन्धिः सन्धिना सन्धिभिः। पुष्पाधानी पुष्पाधान्या पुष्पाधानीभिः। आसक्तिः आसक्त्या आसक्तिभिः। भुशुण्डिः भुशुण्ड्या भुशुण्डिभिः। शङ्कुः शङ्कुना शङ्कुभिः। याता यात्रा यातृभिः। कार्यकर्ता कार्यकर्त्रा कार्यकर्तृभिः। पिता पित्रा पितृभिः। अग्रिमः अभ्यासः। आवरणे दत्तानां शब्दानां तृतीयान्तेन रूपेण एकवचनरूपेण रिक्तस्थलं पूरयत। उदाहरणं विघ्नेशः माता सह काशीं गमिष्यति। विघ्नेशः मात्रा सह काशीं गमिष्यति। अग्रे हरीशः श्रोता सह चर्चां कृतवान्। हरीशः श्रोत्रा सह चर्चां कृतवान्। नागेशः धेनुः सह अरण्यं गतवान्। नागेशः धेन्वा सह अरण्यं गतवान्। सुरेशः मुनिः
सः अग्निहोत्रम् आचरति। सुरेशः मुनिना सह अग्निहोत्रम् आचरति। कल्मेषः दुहिता सह क्रीडति। कल्मेषः दुहित्रा सह क्रीडति। सुनीशः शम्भुः सह चलनचित्रं दृष्टवान्। सुनीशः शम्भुना सह चलनचित्रं दृष्टवान्। सतीशः सुमतिः सह मातुलगृहं गमिष्यति। सतीशः सुमत्या सह मातुलगृहं गमिष्यति। परमेशः भ्राता सह कलहं कृतवान्। परमेशः भ्रात्रा सह कलहं कृतवान्। महेशः अतिथिः सह वायुविहारं करोति। महेशः अतिथिना सह वायुविहारं करोति। वेङ्कटेशः भीरुः सह स्नेहं न इच्छति। वेङ्कटेशः भीरुणा सह स्नेहं न इच्छति। गिरीशः नियुद्धपटुः सह अभ्यासं करिष्यति। गिरीशः नियुद्धपटुना सह अभ्यासं करिष्यति। तृतीयाविभक्तिविषये एषः अस्ति अन्तिमः अभ्यासः। आवरणे दत्तानां शब्दानां तृतीया बहुवचनान्तेन रूपेण रिक्तस्थानानि पूरयत। उदाहरणं विनायकः कृतिः प्रसिद्धः। तृतीया बहुवचनं वक्तव्यम्, अतः विनायकः कृतिभिः प्रसिद्धः। अग्रे वेदिका वक्ता शोभते। वेदिका वक्तृभिः शोभते। सर्वे बालाः पिता सह आगच्छेयुः। सर्वे बालाः पितृभिः सह आगच्छेयुः। तानि नगराणि सेतुः विराजन्ते। तानि नगराणि सेतुभिः विराजन्ते। उदरम्भरिः सह अधिकस्नेहः मास्तु। उदरम्भरिभिः सह अधिकस्नेहः मास्तु। सः पेटिकां रज्जुः बद्धवान्। सः पेटिकां रज्जुभिः बद्धवान्। भ्रमराः मधु मोदन्ते। भ्रमराः मधुभिः मोदन्ते। वाग्मी सूक्तिः जनान् बोधयति। वाग्मी सूक्तिभिः जनान् बोधयति। भवन्तः माता सह क्रीडन्तु। भवन्तः मातृभिः सह क्रीडन्तु। वैद्यः दधि औषधं निर्माति। वैद्यः दधिभिः औषधं निर्माति। शिबिरस्थानं कुटिः पूर्णमस्ति। शिबिरस्थानं कुटिभिः पूर्णम् अस्ति। मित्राणि, वयम् एवं तृतीयाविभक्तेः सर्वविधानि रूपाणि ज्ञातवन्तः, अभ्यासमपि कृतवन्तः। वयम् अग्रिमे पाठे पुनः मिलामः। नमो नमः।